ॐ ॐ ओं गुरुब्रह्म गुरुविष्णु गुरुदेवो महेश्वर गुरुसाक्षात्परब्रह्म तस्मै श्रीगुरवे गुरुवे सर्वलोकानां बिजसेपवरोगिणां नितये सर्वविद्यानां दक्षिणामूर्तये नमः ॐ गं गणपतये नमः अतः शिवगायत्रीमन्त्रः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् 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 तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ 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 तत्पुरुषाय प्रचो विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय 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 विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयाद ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयाद ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः चोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् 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 महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे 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 महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ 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 तत्पुरुषाय विद्महि महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महि महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ तत्पुरुषाय विद्महे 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 महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ सर्वे जनास्विनो भवन्तु